श्रीबटुकभैरवस्तोत्र। ॐ भैरवो भूतनाथश्च भूतात्मा भूतभावनः क्षेत्रज्ञः क्षेत्रपालश्च क्षेत्रदः क्षत्रियो विराट् शंसानवासी मांसांसी खरपरासी स्मरान्तकृत रक्तपः पानपः सिद्धः सिद्धिदः सिद्धिसेवितः कंकालः कालः शमनः कलाकाष्ठातनुः कविः त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचनः शूलपाणिः खड्गपाणिः कंकाली धूम्रलोचनः अभीरुर्भैरवीनाथो भूतपो योगिनीपतिः धनदो धनहारी च धनवान् प्रतिभागवान् नागहारो नागकेशो व्योमकेशः कपालभृत् कालः कपालमाली च कमनीयः कलानिधिः त्रिनेत्रो ज्वलन्नेत्रस्त्री शिखी च त्रिलोकभृत् त्रिवृत्ततनयो डिम्बः शान्तः शान्तजनप्रिया वटुको वटुवेशश्च खट्वाङ्गवरधारकः भूताध्यक्षः पशुपतिर्भिक्षुकः परिचारकः दूतो दिगम्बरः सौरिर्हरिणः पाण्डुलोचनः प्रशान्तः शान्तिदः शुद्धः शङ्करप्रियबान्धवः अष्टमूर्तिर्निधीशश्च ज्ञानचक्षुस्तपोमयः अष्टाधारः षडाधारः सर्पयुक्तः शिखीसखः भूधरो भूधराधीशो भूपतिर्भूधरात्मजः कपालधारी मुण्डी च नागयज्ञोपवीतवान् जृम्भणो मोहनः स्तम्भे मारणः क्षोभणस्तथा शुद्धनीलाञ्जना प्रख्या देहमुण्डविभूषणः बलिभुङ्गनाथो बालो बालपराक्रम सर्वापततारणो दुर्गो दुष्टभूतनिसेवितः कामी कलानिधिः कान्तः कामिनी वसकृद्वशी जगद्रक्षाकरोऽनन्तो मायामन्त्रोऽषधीमयः सर्वसिद्धिप्रदो वैद्यः प्रभविष्णुरिति वही। अष्टोत्तरशतं नाम्नां भैरवस्य महात्मनः मया ते कथितं देवी रहस्य सर्वकामदं य इदं पठते स्तोत्रं नामाष्टशतमुत्तमं न तस्य दुरितं किञ्चिन् न च भूतभयं तथा न शत्रुभ्यो भयं किञ्चित् प्राप्नुयान्मानव क्वचित् पातकेभ्यो भयं नैव पठेत् श्रोत्रमतः सुधीः मारी भये राजभये तथा चौराग्निजे भये औत्पातिके भये चैव तथा दुःस्वप्नपज भये बन्धने च महाघोरे पठे स्तोत्रमनन्यधिः सर्वं प्रशममायाति भयं भैरवकीर्तनात्। ॐ भैरवो भूतनाथश्च भूतात्मा भूतभावनः क्षेत्रज्ञः क्षेत्रपालश्च क्षेत्रदः क्षत्रियो विराट् शंसानवासी मांसांसी खरपरासी स्मरान्तकृत रक्तपः पानपः सिद्धः सिद्धिदः सिद्धिसेवितः कंकालः कालः शमनः कलाकाष्ठातनुः कविः त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचनः शूलपाणिः खड्गपाणिः
कंकाली धूम्रलोचनः अभीरुर्भैरवीनाथो भूतपो योगिनीपतिः धनदो धनहारी च धनवान् प्रतिभागवान् नागहारो नागकेशो व्योमकेशः कपालभृत् कालः कपालमाली च कमनीयः कलानिधिः त्रिनेत्रोज्ज्वलन्नेतस्त्री शिखी च त्रिलोकभृत् त्रिवृत्ततनयो डिम्बः शान्तः शान्तजनप्रियः वटुको वटुवेशश्च खट्वाङ्गवरधारकः भूताध्यक्षः पशुपतिर्भिक्षुकः परिचारकः दूतो दिगम्बरः शौरिर्हरिणः पाण्डुलोचनः प्रशान्तः शान्तिदः शुद्धः शङ्करप्रियबान्धवः अष्टमूर्तिर्निधीशश्च ज्ञानचक्षुस्तपोमयः अष्टाधारः षडाधारः सर्पयुक्तः शिखीसखः भूधरो भूधराधीशो भूपतिर्भूधरात्मजः कपालधारी मुण्डी च नागयज्ञोपवीतवान् जृम्भणो मोहनः स्तम्भे मारणः क्षोभणस्तथा शुद्धनीलाञ्जनप्रख्या देहमुण्डविभूषणः बलिभुङ्गनाथो बालो बालपराक्रम सर्वापततारणो दुर्गो दुष्टभूतनिसेवितः कामी कलानिधिः कान्तः कामिनी वसकृद्वशी जगद्रक्षाकरोऽनन्तो मायामन्त्रोऽषधीमयः सर्वसिद्धिप्रदो वैद्यः प्रभविष्णुरिति वहि अष्टोत्तरशतं नाम्नां भैरवस्य महात्मनः मया ते कथितं देवी रहस्य सर्वकामदं य इदं पठते स्तोत्रं नामाष्टशतमुत्तमं न तस्य दुरितं किञ्चिन् न च भूतभयं तथा न शत्रुभ्यो भयं किञ्चित् प्राप्नुयान्मानव क्वचित् पातकेभ्यो भयं नैव पठेत् श्रोत्रमतः सुधिः मारीभये राजभये तथा चौराग्निजे भये औत्पातिके भये चैव तथा दुःस्वप्नपजभये बन्धने च महाघोरे पठे स्तोत्रमनन्यधिः सर्वं प्रशममायाति भयं भैरवकीर्तनात् ॐ भैरवो भूतनाथश्च भूतात्मा भूतभावनः क्षेत्रज्ञः क्षेत्रपालश्च क्षेत्रदः क्षत्रियो विराट् शंसानवासी मांसांसी खरपरासी स्मरान्तकृत रक्तपः पानपः सिद्धः सिद्धिदः सिद्धिसेवितः कंकालः कालः शमनः कलाकाष्ठा तनुः कविः त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचनः शूलपाणिः खड्गपाणिः कंकाली धूम्रलोचनः अभीरुर्भैरवीनाथो भूतपो योगिनीपतिः धनदो धनहारी च धनवान् प्रतिभागवान् नागहारो नागकेशो व्योमकेशः कपालभृत् कालः कपालमाली च कमनीयः कलानिधिः त्रिनेत्रोज्ज्वलन्नेतस्त्री शिखी च त्रिलोकभृत् त्रिवृत्ततनयो डिम्बः शान्तः शान्तजनप्रियः वटुको वटुवेशश्च खट्वाङ्गवरधारकः भूताध्यक्षः पशुपतिर्भिक्षुकः
भिक्षुकः परिचारकः दूतो दिगम्बरः सौरिर्हरिणः पाण्डुलोचनः प्रशान्तः शान्तिदः शुद्धः शङ्करप्रियबान्धवः अष्टमूर्तिर्निधीशश्च ज्ञानचक्षुस्तपोमयः अष्टाधारः षडाधारः सर्पयुक्तः शिखीसखः भूधरो भूधराधीशो भूपतिर्भूधरात्मजः कपालधारी मुण्डी च नागयज्ञोपवीतवान् जृम्भणो मोहनः स्तम्भी मारणः क्षोभणस्तथा शुद्धनीलाञ्जनप्रख्या देहमुण्डविभूषणः बलिभुङ्गनाथो बालो बालपराक्रम सर्वापततारणो दुर्गो दुष्टभूतनिसेवितः कामी कलानिधिः कान्तः कामिनी वसकृद्वशी जगदरक्षाकरोऽनन्तो मायामन्त्रोऽषधीमयः सर्वसिद्धिप्रदो वैद्यः प्रभविष्णुरिति वही। अष्टोत्तरशतं नाम्नां भैरवस्य महात्मनः मया ते कथितं देवी रहस्य सर्वकामदं य इदं पठते स्तोत्रं नामाष्टशतमुत्तमं न तस्य दुरितं किञ्चिन् न च भूतभयं तथा न शत्रुभ्यो भयं किञ्चित् प्राप्नुयान्मानव क्वचित् पातकेभ्यो भयं नैव पठेत् श्रोत्रमतः सुधीः मारीभये राजभये तथा चौराग्निजे भये औत्पातिके भये चैव तथा दुःस्वप्नपजभये बन्धने च महाघोरे पठे स्तोत्रमनन्यधिः सर्वं प्रशममायाति भयं भैरवकीर्तनात्। ॐ भैरवो भूतनाथश्च भूतात्मा भूतभावनः क्षेत्रज्ञः क्षेत्रपालश्च क्षेत्रदः क्षत्रियो विराट् शंसानवासी मांसांसी खरपरासी स्मरान्तकृत रक्तपः पानपः सिद्धः सिद्धिदः सिद्धिसेवितः कंकालः कालः शमनः कलाकाष्ठातनुः कविः त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचनः शूलपाणिः खड्गपाणिः कंकाली धूम्रलोचनः अभीरुर्भैरवीनाथो भूतपो योगिनीपतिः धनदो धनहारी च धनवान् प्रतिभागवान् नागहारो नागकेशो व्योमकेशः कपालभृत् कालः कपालमाली च कमनीयः कलानिधिः त्रिनेत्रोज्ज्वलन्नेतस्त्री शिखी च त्रिलोकभृत् त्रिवृत्ततनयो डिम्बः शान्तः शान्तजनप्रिया वटुको वटुवेशश्च खट्वाङ्गवरधारकः भूताध्यक्षः पशुपतिर्भिक्षुकः परिचारकः दूतो दिगम्बरः सौरिर्हरिणः पाण्डुलोचनः प्रशान्तः शान्तिदः शुद्धः शङ्करप्रियबान्धवः अष्टमूर्तिर्निधीशश्च ज्ञानचक्षुस्तपोमयः अष्टाधारः षडाधारः सर्पयुक्तः शिखीसखः भूधरो भूधराधीशो भूपतिर्भूधरात्मजः कपालधारी मुण्डी च नागयज्ञोपवीतवान् जृम्भणो मोहनः स्तम्भी मारणः क्षोभणस्तथा शुद्धनीलाञ्जनप्रख्या
देहमुण्डविभूषणः बलिभुङ्गनाथो बालो बालपराक्रमः सर्वापत्तारणो दुर्गो दुष्टभूतनिसेवितः कामी कलानिधिः कान्तः कामिनी वसकृद्वसी जगद्रक्षाकरोऽनन्तो मायामन्त्रोऽसधीमयः सर्वसिद्धिप्रदो वैद्यः प्रभविष्णुरिति वहि। अष्टोत्तरशतं नाम्नां भैरवस्य महात्मनः मया ते कथितं देवी रहस्य सर्वकामदं य इदं पठते स्तोत्रं नामाष्टशतमुत्तमं न तस्य दुरितं किञ्चिन् न च भूतभयं तथा न शत्रुभ्यो भयं किञ्चित् प्राप्नुयान्मानव क्वचित् पातकेभ्यो भयं नैव पठेत् श्रोत्रमतः सुधिः मारीभये राजभये तथा चौराग्निजे भये औत्पातिके भये चैव तथा दुःस्वप्नपजभये बन्धने च महाघोरे पठे स्तोत्रमनन्यधिः सर्वं प्रशममायाति भयं भैरवकीर्तनात्। ॐ भैरवो भूतनाथश्च भूतात्मा भूतभावनः क्षेत्रज्ञः क्षेत्रपालश्च क्षेत्रदः क्षत्रियो विराट् शंसानवासी मांसांसी खरपरासी स्मरान्तकृत रक्तपः पानपः सिद्धः सिद्धिदः सिद्धिसेवितः कंकालः कालः शमनः कलाकाष्ठातनुः कविः त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचनः शूलपाणिः खड्गपाणिः कंकाली धूम्रलोचनः अभीरुर्भैरवीनाथो भूतपो योगिनीपतिः धनदो धनहारी च धनवान् प्रतिभागवान् नागहारो नागकेशो व्योमकेशः कपालभृत् कालः कपालमाली च कमनीयः कलानिधिः त्रिनेत्रो ज्वलन्नेत्रस्त्री शिखी च त्रिलोकभृत् त्रिवृत्ततनयो डिम्बः शान्तः शान्तजनप्रियः वटुको वटुवेशश्च खट्वाङ्गवरधारकः भूताध्यक्षः पशुपतिर्भिक्षुकः परिचारकः दूतो दिगम्बरः सौरिर्हरिणः पाण्डुलोचनः प्रशान्तः शान्तिदः शुद्धः शङ्करप्रियबान्धवः अष्टमूर्तिर्निधीशश्च ज्ञानचक्षुस्तपोमयः अष्टाधारः षडाधारः सर्पयुक्तः शिखीसखः भूधरो भूधराधीशो भूपतिर्भूधरात्मजः कपालधारी मुण्डी च नागयज्ञोपवीतवान् जृम्भणो मोहनः स्तम्भी मारणः क्षोभणस्तथा शुद्धनीलाञ्जनप्रख्या देहमुण्डविभूषणः बलिभुङ्गनाथो बालो बालपराक्रमः सर्वापत्तारणो दुर्गो दुष्टभूतनिसेवितः कामी कलानिधिः कान्तः कामिनी वसकृद्वसी जगद्रक्षाकरोऽनन्तो मायामन्त्रोऽसधीमयः सर्वसिद्धिप्रदो वैद्यः प्रभविष्णुरिति वहि। अष्टोत्तरशतं नाम्नां भैरवस्य महात्मनः मया ते कथितं देवी रहस्य सर्वकामदं य इदं पठते स्तोत्रं
नामाष्टशतमुत्तमम् न तस्य दुरितं किञ्चिन् न च भूतभयं तथा न शत्रुभ्यो भयं किञ्चित् प्राप्नुयान्मानव क्वचित् पातकेभ्यो भयं नैव पठेत् श्रोत्रमतः सुधीः मारीभये राजभये तथा चौराग्निजे भये औत्पातिके भये चैव तथा दुःस्वप्नपज भये बन्धने च महाघोरे पठे स्तोत्रमनन्यधिः सर्वं प्रशममायाति भयं भैरवकीर्तनात्। ॐ भैरवो भूतनाथश्च भूतात्मा भूतभावनः क्षेत्रज्ञः क्षेत्रपालश्च क्षेत्रदः क्षत्रियो विराट् शंसानवासी मांसांसी खरपरासी स्मरान्तकृत रक्तपः पानपः सिद्धः सिद्धिदः सिद्धिसेवितः कंकालः कालः शमनः कलाकाष्ठातनुः कविः त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचनः शूलपाणिः खड्गपाणिः कंकाली धूम्रलोचनः अभीरुर्भैरवीनाथो भूतपो योगिनीपतिः धनदो धनहारी च धनवान् प्रतिभागवान् नागहारो नागकेशो व्योमकेशः कपालभृत् कालः कपालमाली च कमनीयः कलानिधिः त्रिनेत्रो ज्वलन्नेतस्त्री शिखी च त्रिलोकभृत् त्रिवृत्ततनयो डिम्बः शान्तः शान्तजनप्रिया वटुको वटुवेशश्च खट्वाङ्गवरधारकः भूताध्यक्षः पशुपतिर्भिक्षुकः परिचारकः दूतो दिगम्बरः सौरिर्हरिणः पाण्डुलोचनः प्रशान्तः शान्तिदः शुद्धः शङ्करप्रियबान्धवः अष्टमूर्तिर्निधीशश्च ज्ञानचक्षुस्तपोमयः अष्टाधारः षडाधारः सर्पयुक्तः शिखीसखः भूधरो भूधराधीशो भूपतिर्भूधरात्मजः कपालधारी मुण्डी च नागयज्ञोपवीतवान् जृम्भणो मोहनः स्तम्भी मारणः क्षोभणस्तथा शुद्धनीलाञ्जना प्रख्या देहमुण्डविभूषणः बलिभुङ्गनाथो बालो बालपराक्रम सर्वापततारणो दुर्गो दुष्टभूतनिसेवितः कामी कलानिधिः कान्तः कामिनी वसकृद्वशी जगदरक्षाकरोऽनन्तो मायामन्त्रोऽषधीमयः सर्वसिद्धिप्रदो वैद्यः प्रभविष्णुरिति वही अष्टोत्तरशतं नाम्नां भैरवस्य महात्मनः मया ते कथितं देवी रहस्य सर्वकामदं य इदं पठते स्तोत्रं नामाष्टशतमुत्तमम् न तस्य दुरितं किञ्चिन् न च भूतभयं तथा न शत्रुभ्यो भयं किञ्चित् प्राप्नुयान्मानव क्वचित् पातकेभ्यो भयं नैव पठेत् श्रोत्रमतः सुधीः मारीभये राजभये तथा चौराग्निजे भये औत्पातिके भये चैव तथा दुःस्वप्नपज भये बन्धने च महाघोरे पठे स्तोत्रमनन्यधिः सर्वं प्रशममायाति भयं भैरवकीर्तनात्। ॐ भैरवो भूतनाथश्च
भूतात्मा भूतभावनः क्षेत्रज्ञः क्षेत्रपालश्च क्षेत्रदः क्षत्रियो विराट् शंसानवासी मांसांसी खरपरासी स्मरान्तकृत रक्तपः पानपः सिद्धः सिद्धिदः सिद्धिसेवितः कंकालः कालः शमनः कलाकाष्ठा तनुः कविः त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचनः शूलपाणिः खड्गपाणिः कंकाली धूम्रलोचनः अभीरुर्भैरवीनाथो भूतपो योगिनीपतिः धनदो धनहारी च धनवान् प्रतिभागवान् नागहारो नागकेशो व्योमकेशः कपालभृत् कालः कपालमाली च कमनीयः कलानिधिः त्रिनेत्रोज्ज्वलन्नेतस्त्री शिखी च त्रिलोकभृत् त्रिवृत्ततनयो डिम्बः शान्तः शान्तजनप्रियः वटुको वटुवेशश्च खट्वाङ्गवरधारकः भूताध्यक्षः पशुपतिर्भिक्षुकः परिचारकः दूतो दिगम्बरः सौरिर्हरिणः पाण्डुलोचनः प्रशान्तः शान्तिदः शुद्धः शङ्करप्रियबान्धवः अष्टमूर्तिर्निधीशश्च ज्ञानचक्षुस्तपोमयः अष्टाधारः षडाधारः सर्पयुक्तः शिखीसखः भूधरो भूधराधीशो भूपतिर्भूधरात्मजः कपालधारी मुण्डी च नागयज्ञोपवीतवान् जृम्भणो मोहनः स्तम्भी मारणः क्षोभणस्तथा शुद्धनीलाञ्जनप्रख्या देहमुण्डविभूषणः बलिभुङ्गनाथो बालो बालपराक्रम सर्वापततारणो दुर्गो दुष्टभूतनिसेवितः कामी कलानिधिः कान्तः कामिनी वसकृद्वशी जगद्रक्षाकरोऽनन्तो मायामन्त्रोषधीमयः सर्वसिद्धिप्रदो वैद्यः प्रभविष्णुरिति वही अष्टोत्तरशतं नाम्नां भैरवस्य महात्मनः मया ते कथितं देवी रहस्य सर्वकामदम् य इदं पठते स्तोत्रं नामाष्टशतमुत्तमम् न तस्य दुरितं किञ्चिन् न च भूतभयं तथा न शत्रुभ्यो भयं किञ्चित् प्राप्नुयान्मानव क्वचित् पातकेभ्यो भयं नैव पठेत् श्रोत्रमतः सुधीः मारीभये राजभये तथा चौराग्निजे भये औत्पातिके भये चैव तथा दुःस्वप्नपजभये बन्धने च महाघोरे पठे स्तोत्रमनन्यधिः सर्वं प्रशममायाति भयं भैरवकीर्तनात् ॐ भैरवो भूतनाथश्च भूतात्मा भूतभावनः क्षेत्रज्ञः क्षेत्रपालश्च क्षेत्रदः क्षत्रियो विराट् शंसानवासी मांसांसी खरपरासी स्मरान्तकृत रक्तपः पानपः सिद्धः सिद्धिदः सिद्धिसेवितः कंकालः कालः शमनः कलाकाष्ठा तनुः कविः त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचनः शूलपाणिः खड्गपाणिः कंकाली धूम्रलोचनः अभीरुर्भैरवीनाथो भूतपो योगिनीपतिः
धनदो धनहारी च धनवान् प्रतिभागवान् नागहारो नागकेशो व्योमकेशः कपालभृत् कालः कपालमाली च कमनीयः कलानिधिः त्रिनेत्रोज्ज्वलन्नेतस्त्री शिखी च त्रिलोकभृत् त्रिवृत्ततनयो डिम्बः शान्तः शान्तजनप्रिया वटुको वटुवेशश्च खट्वाङ्गवरधारकः भूताध्यक्षः पशुपतिर्भिक्षुकः परिचारकः दूतो दिगम्बरः सौरिर्हरिणः पाण्डुलोचनः प्रशान्तः शान्तिदः शुद्धः शङ्करप्रियबान्धवः अष्टमूर्तिर्निधीशश्च ज्ञानचक्षुस्तपोमयः अष्टाधारः षडाधारः सर्पयुक्तः शिखीसखः भूधरो भूधराधीशो भूपतिर्भूधरात्मजः कपालधारी मुण्डी च नागयज्ञोपवीतवान् जृम्भणो मोहनः स्तम्भी मारणः क्षोभणस्तथा शुद्धनीलाञ्जना प्रख्या देहमुण्डविभूषणः बलिभुङ्गनाथो बालो बालपराक्रम सर्वापततारणो दुर्गो दुष्टभूतनिसेवितः कामी कलानिधिः कान्तः कामिनी वसकृद्वशी जगदरक्षाकरोऽनन्तो मायामन्त्रोऽषधीमयः सर्वसिद्धिप्रदो वैद्यः प्रभविष्णुरिति वही अष्टोत्तरशतं नाम्नां भैरवस्य महात्मनः मया ते कथितं देवी रहस्य सर्वकामदं य इदं पठते स्तोत्रं नामाष्टशतमुत्तमं न तस्य दुरितं किञ्चिन् न च भूतभयं तथा न शत्रुभ्यो भयं किञ्चित् प्राप्नुयान्मानव क्वचित् पातकेभ्यो भयं नैव पठेत् श्रोत्रमतः सुधिः मारीभये राजभये तथा चौराग्निजे भये औत्पातिके भये चैव तथा दुःस्वप्नपजभये बन्धने च महाघोरे पठे स्तोत्रमनन्यधिः सर्वं प्रशममायाति भयं भैरवकीर्तनात् ॐ भैरवो भूतनाथश्च भूतात्मा भूतभावनः क्षेत्रज्ञः क्षेत्रपालश्च क्षेत्रदः क्षत्रियो विराट् शंसानवासी मांसांसी खरपरासी स्मरान्तकृत रक्तपः पानपः सिद्धः सिद्धिदः सिद्धिसेवितः कंकालः कालः शमनः कलाकाष्ठातनुः कविः त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचनः शूलपाणिः खड्गपाणिः कंकाली धूम्रलोचनः अभीरुर्भैरवीनाथो भूतपो योगिनीपतिः धनदो धनहारी च धनवान् प्रतिभागवान् नागहारो नागकेशो व्योमकेशः कपालभृत् कालः कपालमाली च कमनीयः कलानिधिः त्रिनेत्रोज्ज्वलन्नेतस्त्री शिखी च त्रिलोकभृत् त्रिवृत्ततनयो डिम्बः शान्तः शान्तजनप्रिया वटुको वटुवेशश्च खट्वाङ्गवरधारकः भूताध्यक्षः पशुपतिर्भिक्षुकः परिचारकः दूतो दिगम्बरः सौरिर्हरिणः पाण्डुलोचनः
प्रशान्तः शान्तिदः शुद्धः शङ्करप्रियबान्धवः अष्टमूर्तिर्निधीशश्च ज्ञानचक्षुस्तपोमयः अष्टाधारः षडाधारः सर्पयुक्तः शिखीसखः भूधरो भूधराधीशो भूपतिर्भूधरात्मजः कपालधारी मुण्डी च नागयज्ञोपवीतवान् जृम्भणो मोहनः स्तम्भे मारणः क्षोभणस्तथा शुद्धनीलाञ्जनप्रख्या देहमुण्डविभूषणः बलिभुङ्गनाथो बालो बालपराक्रम सर्वापततारणो दुर्गो दुष्टभूतनिसेवितः कामी कलानिधिः कान्तः कामिनी वसकृद्वशी जगद्रक्षाकरोऽनन्तो मायामन्त्रोऽषधीमयः सर्वसिद्धिप्रदो वैद्यः प्रभविष्णुरिति वहि अष्टोत्तरशतं नाम्नां भैरवस्य महात्मनः मया ते कथितं देवी रहस्य सर्वकामदं य इदं पठते स्तोत्रं नामाष्टशतमुत्तमं न तस्य दुरितं किञ्चिन् न च भूतभयं तथा न शत्रुभ्यो भयं किञ्चित् प्राप्नुयान्मानव क्वचित् पातकेभ्यो भयं नैव पठेत् श्रोत्रमतः सुधिः मारीभये राजभये तथा चौराग्निजे भये औत्पातिके भये चैव तथा दुःस्वप्नपजभये बन्धने च महाघोरे पठे स्तोत्रमनन्यधिः सर्वं प्रशममायाति भयं भैरवकीर्तनात् ॐ भैरवो भूतनाथश्च भूतात्मा भूतभावनः क्षेत्रज्ञः क्षेत्रपालश्च क्षेत्रदः क्षत्रियो विराट् शंसानवासी मांसांसी खरपरासी स्मरान्तकृत रक्तपः पानपः सिद्धः सिद्धिदः सिद्धिसेवितः कंकालः कालः शमनः कलाकाष्ठातनुः कविः त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचनः शूलपाणिः खड्गपाणिः कंकाली धूम्रलोचनः अभीरुर्भैरवीनाथो भूतपो योगिनीपतिः धनदो धनहारी च धनवान् प्रतिभागवान् नागहारो नागकेशो व्योमकेशः कपालभृत् कालः कपालमाली च कमनीयः कलानिधिः त्रिनेत्रो ज्वलन्नेतस्त्री शिखी च त्रिलोकभृत् त्रिवृत्ततनयो डिम्बः शान्तः शान्तजनप्रिया वटुको वटुवेशश्च खट्वाङ्गवरधारकः भूताध्यक्षः पशुपतिर्भिक्षुकः परिचारकः दूतो दिगम्बरः शौरिर्हरिणः पाण्डुलोचनः प्रशान्तः शान्तिदः शुद्धः शङ्करप्रियबान्धवः अष्टमूर्तिर्निधीशश्च ज्ञानचक्षुस्तपोमयः अष्टाधारः षडाधारः सर्पयुक्तः शिखीसखः भूधरो भूधराधीशो भूपतिर्भूधरात्मजः कपालधारी मुण्डी च नागयज्ञोपवीतवान् जृम्भणो मोहनः स्तम्भे मारणः क्षोभणस्तथा शुद्धनीलाञ्जनप्रख्या देहमुण्डविभूषणः बलिभुङ्गनाथो बालो बालपराक्रम
सर्वापततारणो दुर्गो दुष्टभूतनिसेवितः कामी कलानिधिः कान्तः कामिनी वसकृद्वशी जगद्रक्षाकरोऽनन्तो मायामन्त्रोऽसधीमयः सर्वसिद्धिप्रदो वैद्यः प्रभविष्णुरिति वही। अष्टोत्तरशतं नाम्नां भैरवस्य महात्मनः मया ते कथितं देवी रहस्य सर्वकामदम्। य इदं पठते स्तोत्रं नामाष्टशतमुत्तमम् न तस्य दुरितं किञ्चिन् न च भूतभयं तथा न शत्रुभ्यो भयं किञ्चित् प्राप्नुयान्मानव क्वचित् पातकेभ्यो भयं नैव पठेत् श्रोत्रमतः सुधीः। मारी भये राजभये तथा चौराग्निजे भये औत्पातिके भये चैव तथा दुःस्वप्नपज भये बन्धने च महाघोरे पठे स्तोत्रमनन्यधिः सर्वं प्रशममायाति भयं भैरवकीर्तनात्।